कृष्णा कृष्णा हरे हरे, हरे राम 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 हरे हरे। अथ दिव्यज्ञानयोगो नाम सप्तमोऽध्यायः। श्रीभगवानुवाच, मय्या सप्तमनः पार्थ, योगं युञ्जन्मदाश्रय, असंशयं समग्रं मम, यथा ज्ञास्यसि तच्छृणु। ज्ञानं देहं सविज्ञानम् इदं वक्ष्यामि अशेषतः, यज्ज्ञात्वा नेह भूयोन्यत् ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये, यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः। भूमिरापो नलो वायुः, कं मनो बुद्धिरेव च, अहंकार इति यं मे, भिन्ना प्रकृतिरश्रदा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां, जीवभूतं महाबाहो येदं धायते जगत्। एतद्योनीनि भूतानि सर्वाणि त्युपधारय, अहं कृष्णस्य जगतः प्रभवः प्रलयस्तदा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय, मयि सर्वमिदं प्रोत्रं सूत्रे मणिगणा इव। रसोऽहम् अप्सु कौन्तेय, तवास्मि शशिसूरयो, प्रणमः सर्ववेदेषु, शब्दः पौरुषं नृषु। पुण्यो गन्धः पृथ्व्यां च, तेजश्चास्मि विभावसौ, जीवनं सर्वभूतेषु, तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विधि पार्थ सनातनम्, बुद्धिर्बुद्धिमतामस्मि, तेजस्तेजस्विनामहम्। बलं बलवताचाहं, कामरागविवर्जितं, धर्माविरुद्धो भूतेषु, कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा, राजसस्तामसश्च ये, मल एवेति तान्विद्धि, नवहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावै तेभिः सर्वमिदं जगत् मोहितं नाभिजानाति, मामेव्यः परमव्ययम्। दैवी एषा गुणमयी मम माया दुरद्वया, मामेव ये प्रपद्यन्ते, मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते न राधमा, मायया पर्तज्ञानम् आशुरं भावमाश्रिता, चतुर्विधा भजन्ति मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ, तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोऽत्यर्थम् अहं स च मम प्रिय, उदाराः सर्व एवैते ज्ञानी त्वत्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्, बहूनां जन्मनां वन्दे ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभ, कामैस्तर्हितज्ञानम् प्रपद्यन्ते नरा देवता। तं तं नियममास्थाय प्रकृता नियता स्वया, यो यो याम्यां तनुं भक्तः
श्रद्धयार्जितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च तथा कामान् मयैव विहितान् हि तान् अन्तवत्तु फलं चेषां तद्भवत्यल्पमेतसां देवान् देवरजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तम् अव्यक्तिमापन्नम् मन्यन्ते मामबुद्धया परं भावम् अजानन्तो मामव्ययम् अनुष्टमम् नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नापि जानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेदन कश्चन यच्छेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप येषां त्वन्तगतं पापम् जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् सादिभूतादिदैवं मां सादियज्ञं च ये विदु प्रयाणकाले विजन्मां ते विदुर्युक्तचेतसाम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे दिव्यज्ञानयोगो नाम सतमोऽध्यायः अथ अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तमम् आदिभूतं च किं प्रोक्तम् आदिदैवं किमुच्यते आदियज्ञः कथं पोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथम् ज्ञेयोऽस्मि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो ध्यात्ममुच्यते भूतभावे द्भवकरो विसर्गकर्मसंहितः आदिभूतं क्षरो भावो पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतावर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरम् यः प्रयाति स मद्भावम् याति नस्यत्र संशय यं यं वापि स्मरन् भावम् चलन्त्यन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युद्ध च मयार्पितं मनो बुद्धि तामेवैष्यसि असंशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमपुरुषं दिव्यं याति पाठानुचिन्तयन् कविं पुराणम् अनुशासितारम् आणोणणीया समनुस्मरेद्य सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णम् रमसा परस्तात् यदक्षरं वेदविदो वदन्ति विशन्ति यदयोगीतराग प्रयाणकाले मनसा चलेन
भक्त्या युक्तो योगबलेन चैव ब्रुवोर्मध्ये प्राणावेश्य सम्यक् सतं परमपुरुषं भवेति दिव्यम्। यदक्षरं वेदविदो वदन्ति विशन्ति यत्तर्तयो वीतराग यदिच्छन्तो ब्रह्मचर्यं चरन्ति तते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोरिद्धि निरुद्ध्य च मूर्धन्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ॐमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहम् स याति परमां गतिम् अनन्यचेता सा सततम् यो मां स्मरति नित्यशः तस्याहं सुलभं पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्म भुवनालोका पुनरावृत्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अर्यद्ब्रह्मणो विदु रात्रिं युगसहस्रान्ता ते होत्रात्रिर्विदो जना अव्यक्ताव्यक्तया सर्वा प्रभवत्य परागमे रात्यागमे प्रलीयन्ते तत्रैवायक्तसङ्गते भूतग्रामः स एवायम् भूत्वा भूत्वा प्रलीयते रात्यागमे वशः पार्थ।